अथ चतुरशीतितमोऽध्यायः। श्रीशुक उवाच श्रुत्वा प्रेतासु बलपुत्र्यथ याज्ञसेनी माधव्यथ चितिपपत्युत स्वगोप्यः कृष्णेऽखिलात्मनि हरौ प्रणयानुबन्धम् सर्वाभिषेस्म्युरलमश्रुकलाकुलाक्षः इति सम्भाषमाणासु स्त्रीभिः श्रीषु नृभिर्निषु आययुर्मुनयस्तस्य कृष्णरामदिदृक्षया द्वैपायनो नारदश्च च्यवनो देवलोषितः विश्वामित्रः सतानन्दो भरद्वाजोऽथ गौतमः रामः सशिष्यो भगवान् वसिष्ठो गालवो भृगुः पुलस्त्यः कश्यपोत्रिश्च मार्कण्डेयो बृहस्पतिः वितत्रितश्चैकतश्च ब्रह्मपुत्रास्तथाङ्गिराः अगस्त्यो याज्ञवल्क्यश्च वामदेवादयो परे तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः पाण्डवः कृष्णरामौ च प्रणेमुर्विश्ववन्दितान् तानानर्चु यथा सर्वे सह रामोच्युतोऽर्चयत् स्वागतासनपाद्यार्घ माल्यधूपानुलेपनैः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः सदसस्तस्य महतो यतो वाचोऽनुशृण्वतः श्रीभगवानुवाच अहो वयं जन्मभृतो लब्धं कार्त्स्नेन तत्फलं देवानामपि दुष्प्रापं यद् योगेश्वरदर्शनं किं स्वल्पतपसां नृणाम् अर्चायां देवचक्षुषां दर्शनस्पर्शनस्प्रश्न प्रह्वपादार्चनादिकम् नह्यमह्यानि तीर्थानि न देवा मृत्शिलामया ते पुनन्त्युरुकालेन दर्शनादेव साधवः नाग्निर्न सूर्यो न च चन्द्रतारका न भोर्जलं खं श्वसनोऽथ वाङ्मनः उपासिता वेदकृतहरन्त्यगं विपस्थितो घ्नन्ति मुहूर्तसेवया यस्यात्मबुद्धिः कोणापेत्रिधातुके स्वधिः कलत्रादिषु भौमयुज्यधि यत्तीर्थबुद्धिः सलिलेन करे चेत् जने स्वभिज्ञेषु स एव गोखरः। श्रीशुक उवाच निसम्मेत्थं भगवतः कृष्णस्य कुण्ठमेधसः वचो दुरन्वयं विप्रास् तूष्णीमासन् भ्रमद्वियः चिरं विमृश्य मुनय ईश्वरस्येषितव्यतां जनसङ्ग्रह इत्यूचुः स्मयन्तस्तं जगद्गुरुं मुनय ऊचुः यन्मायया तत्त्ववेदतमाभयं विमोहिता मे ससृजामधीश्वरा यदेशिताभ्यायति गूढैहया अहो विचित्रं भगवद्विचेष्टितम् अनीह एतद्बहुदैकात्मना सृजत्यभात्यति न बाध्यते यथा भौमैर्हि भूमिर्बहुनामरूपिणी अहो विभुं न सरितं विडम्बनम् अथापि काले स जना विगोप्तये विवर्षिषत्वं खलनिग्रहाय च
स्वलीलया वेदपथं सनातनं वर्णाश्रमात्मा पुरुषः परो भवान् ब्रह्मते हृदयं शुक्लं तपः स्वाध्याय संयमैः यत्रोपलब्धं सद्व्यक्तमव्यक्तं च ततः परं तस्मात् ब्रह्मकुलं ब्रह्मन् सहस्रयोनि स्वमात्मनः सभाजयसि सद्धाम तद्ब्रह्मण्याग्रणिर्भवान् अथ नो जन्म साफल्यं विद्यायास्तव सदृशः त्वया संगम्य सद्गत्या यदन्तश्रेयसां परः नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे स्वयोगमाययाच्छन्ना महिम्ने परमात्मने नयं विदन्त्यमी भूपा एकारामश्च वृष्णयः मायाजवनिकाच्छन्ना मात्मानं कालमीश्वरम् यथा सयानः पुरुषः आत्मानं गुणतत्त्वदृक् नाममात्रेन्द्रियाभातं न वेदरहितं परम् एवं त्वा नाममात्रेषु विषयेष्विन्द्रियेहया मायया बिभ्रमच्चित्तो न वेद मृत्युमप्लवात् तस्याद्यते ददृशि माङ्घ्रिममोघमार्षा तीर्थास्पदं हृदि कृतं सुविपक्वयोगैः उत्सिक्तभक्त्युपहता सयजीवकोशा आपुर्भवद्गतिमथोऽनुगृहाण भक्तान् श्रीशुक उवाच इत्यनुज्ञाप्य दासार्हं धृतराष्ट्रं युधिष्ठिरम् राजर्षे स्वाश्रमान् गन्तुं मुनयो दधिरे मनः तद्वीक्ष्य तानुपव्रज्य वसुदेवो महायशः प्रणम्य चोपसङ्गृह्य बभासेदं सुयन्त्रितः वसुदेव उवाच नमो वः सर्वदेवेभ्यः ऋषयः श्रोतुमर्हथ कर्मणा कर्मनिर्हारो यथा सन्नस्तदुच्यताम् नारद उवाच नातिचित्रमिदं विप्रा वसुदेवो बुभुत्सया कृष्णं मत्वार्भकं यन्नः पृच्छति श्रेयात्मनः सन्निकर्षो हि मर्त्यानाम् अनादरणकारणं गाङ्गं हित्वा यथान्याभस्तत्रत्यो याति शुद्धये यस्यानुभूतिः कालेन लयोत्पत्त्यादिनाश्य वै स्वतोऽन्यस्मात् स गुणतो न कुतश्च नरिष्यति तं क्लेशकर्म परिपाकगुणा प्रवाहे अव्याहतानुभवमेश्वरमाद्वितीयं प्राणादिभिः स्वविभवैरुपगूढमन्यो मन्येत सूर्यमिव मेघमिहोपरागैः अतो चुर्मुनयो राजन् नाभाष्यानकदन्दुभिं सर्वेषां शृण्वतां राज्ञां तथैवाच्युतरामयो कर्मणा कर्मनिर्हार एष साधुनिरूपितः यच्छ्रद्धया यद्विष्णुं सर्वयज्ञेश्वरं मखैः चित्तस्योपशमोऽयं वै कविभिः सहस्रचक्षुषा दर्शितः सुगमो योगो
धर्मस्तात्ममुदावह अयं स्वस्त्ययनः पन्था द्विजातिर्गृहमेधिनः यश्रद्धयाप्तवित्तेन शुक्ले निज्येत पूरुषः वित्तैषणायज्ञदानैः गृहैदारसुतैषणाम् आत्मलोकैषणां देव कालेन विसृजित बुधः ग्रामे त्यक्तैषणा सर्वे ययुर्धीरास्तपोवनम् ऋणैः श्रीभिर्द्विजो जातो देवर्षि पितॄणां प्रभो यज्ञाध्ययनपुत्रैस्तान् निस्तीर्यः त्यजन् पतेत् त्वं त्वद्य मुक्तो द्वाभ्यां वै ऋषिपित्रोर्महामते यज्ञैः देवर्णमुन्मुच्य ऋणो शरणो भव वसुदेव भवान्नूनं भक्त्या परमया हरिं जगतामीश्वरं प्रार्च्यः स यद्वां पुत्रतां गतः श्रीशुक उवाच इति तद्वचनं श्रुत्वा वसुदेवो महामनाः तान् ऋषि नृत्विजो बभ्रे मूर्ध्ना नम्य प्रसाद्य च त एनां ऋषयो राजन् वृता धर्मेण धार्मिकं तस्मिन्नयाजयन् क्षेत्रे मखैरुत्तमकल्पकैः तदीक्षायां प्रवृत्तायां वृष्णयः पुष्करस्रजः स्नाता सुवाससो राजन् राजानः सुष्ठुलङ्कृताः तन्महिष्यश्च मुदिता निष्ककण्ठः सुवाससः दीक्षाशालामुपजग्मु रालिप्ता वस्तुपाणयः नेदुर्मृदङ्गपटः शङ्खभैर्यानकादयः नृतुर्नटनर्तक्या तुष्टुवुः सुतमागधाः जगुः सुकण्ठ्यो गन्धर्व्यः सङ्गीतं सह भर्तृकाः तमभ्यसिञ्चन् विधिवद तमव्यक्तमृत्विजः पत्नीभिरष्टादशभिः सोमराजमिवोड्डुभिः ताभिर्दुकूलबलैः हारनूपुरकुण्डलैः स्वलङ्कृताभिर्विभवो दीक्षितो जिनसंवृतः तस्यर्त्विजो महाराजा रत्नकौशेयवाससः ससदस्य विरेजुस्ते यथा वृत्रहणोद्धरे तदा रामश्च कृष्णश्च स्वैः स्वैः बन्धुभिरन्वितो रेजतुः स्वसुतैदारैः जिवेशौ स्वविभूतिभिः इजेनु यज्ञं विधिना अग्निहोत्रादिलक्षणैः प्राकृतैः वैकृते यज्ञैः द्रव्यज्ञानक्रियेश्वरम् अथर्त्विग्भ्यो ददात् काले यथाम्नातं सदक्षिणाः स्वलङ्कृतेभ्योऽलङ्कृत्य गोभूकन्या महाधनाः पत्नी संया जावभृत्यैश्चरित्वा ते महर्षयः सस्नुः रामहृदे विप्रा यजमानपुरःसराः स्नातोऽलङ्कारवासांसे वन्दिभ्यो दात्तथा श्रियः ततः स्वलङ्कृतो वर्णा नास्वभ्योऽन्येन पूजयात् बन्धुन् सदारान् ससुतान् पारिबर्हेण भूयसा विदर्भकोसलकुरुन् काशिकेकयसृञ्जयान् सदस्यर्त्विकसुरगणान् नृभूतपितृचारणान् श्रीनिकेतमनुज्ञाप्य संसन्तः प्रययुः क्रतुम् धृतराष्ट्रोऽनुजः पार्थ
भीष्मो द्रोणः पृथायमो नारदो भगवान् व्यासः सुहृत् सम्बन्धि बान्धवाः बन्धुन् परिष्वज्य यदून् सौहृदात् क्लिन्न चेतसः ययुर्विरह कृच्छ्रेण स्वदेशांस्तापरे जनाः नन्दत्सु सह गोपालैः बृहत्या पूजयार्चितः कृष्णरामोऽग्रसेनाद्यैर्न्यवात्सित् बन्धुवत्सलः वसुदेवोञ्जसोत्तीर्य मनोरथमहार्णवम् सुहृद्वृतः प्रीतमना नन्दमाह करे स्पृशन् वसुदेव उवाच भ्रातरे सकृतः पाशो नृणाम्यः स्नेहसङ्गितः तं दुस्त्यजामहं मन्ये शूराणामपि योगिनाम् अस्मास्वप्रतिकल्पेयं यत्कृतज्ञेषु सत्तमैः मैत्र्यर्पिता फलावापि न निवर्तेत कर्हिचेत् प्रागकल्पात् सकुशलं भ्रातरभो नाचरामहे अधुना श्रीमदान्धाक्ष न पश्यामः पुरः सतः महाराज्य श्रीरभूत्पुंसः श्रेयस्कामस्य मानद स्वजनानुत बन्धुन् वा न पश्यति ययान्धदृक् श्रीशुक उवाच एवं सौहृदसौथिल्य चित्त आनकदुन्दुभिः रुरोध तत्कृतां मैत्रीं स्मरन्नश्रो विलोचनः नन्दस्तु सख्युः प्रियकृत् प्रेम्णा गोविन्दरामयोः अद्य स्व इति मासां स्त्रीन् यदुभिर्मानितो वसात् ततः कामैः पूर्यमाणः स ब्रजः सह बान्धवः परार्घ्याभरणाच्छौम नानानर्घ्यपरिच्छदैः वसुदेवोग्रसेनाभ्यां कृष्णोद्धवबलादिभिः दत्तमादाय पारिवर्ह यापितो यद्भिर्ययो नन्दो गोपाश्च गोप्यश्च गोविन्दचरणाम्बुजे मनः क्षिप्तं पुनर्हर्तो मनीषा मथुरां ययोः बन्धुस प्रतियातेषु वृष्णयः कृष्णदेवताः वीक्ष प्रावृषमासन्नां ययुर्द्वारवतीं पुनः जनेभ्यः कथयञ्चक्रोर्यदुदेव महोत्सवं यदासीत्तीर्थयात्रायां सुहृत्सन्दर्शनादिकं जय जयति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे तीर्थयात्रानुवर्णनं नाम 84तमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे
लक्ष्मी नारायण वासुदेव, हे लक्ष्मी नारायण वासुदेव।